नमो नमः। आचार्य प्रथम वर्षस्य चतुर्थपत्रं वैयाकरणभूषणसार ग्रंथः अस्ति। तत्र नयर्थ प्रकरणम् आश्रित्य अत्र किञ्चित् अहं समुपस्थापये। नयर्थः कः इति जिज्ञासायां प्रथमं श्लोकं लिखति कौण्डभट्टः। नय समासे चापरस्य प्राधान्यात् सर्वनामता आरोपितत्वं नयद्योत्यं न ह्यसोप्यति सर्ववत्। नयः यः अर्थः भवति स च अर्थः द्वितीयार्थो भवति। यतो हि नय निपात अस्ति, नय निपातः अस्ति, अस्मात् कारणात् नयर्थः द्वितीयार्थो भवति। अस्मात् कारणात् उच्यते नय समासे। यत्र नय समासो भवति तत्र नय समासे चापरस्य अपरस्य उत्तरपदार्थस्य प्राधान्यात्, तत्र उत्तरपदार्थस्य प्राधान्यं भवति। यतो हि नय समासः भवति तर्हि तत्पुरुष समासः। नय समासे उत्तरपदार्थस्य प्राधान्यात् सर्वनामता सिद्ध्यति। यथा न सर्वः असर्वः, न सर्वः असर्वः इत्यत्र नय तत्पुरुष समासः अस्ति। नय तत्पुरुष समासः अस्ति, अत्र उत्तरपदार्थः सर्वशब्दः अस्ति। तत् सर्वशब्दस्य प्राधान्यम् अस्ति। सर्वशब्दस्य प्राधान्यात् सर्वनाम संज्ञा सिद्ध्यति। अतः असर्व इत्यस्य सर्वनाम संज्ञा भवति। सर्वाद्यन्तस्यापि सर्वनाम संज्ञा भवति। द्वन्द्वे च इति ज्ञापकात् प्रयोजनं सर्वनामाव्ययादीनाम् इत्यादि वार्तिकाच्च तदन्तस्यापि सर्वनाम संज्ञा भवति। अस्मात् कारणात् असर्व इत्यस्य सर्वनाम संज्ञा भवति उत्तरपदार्थस्य प्राधान्यात्। तदानीम् असर्वस्मै इति रूपं सिद्धं भवति। असर्वस्मै इति रूपं साधु अस्ति। असर्वाय इति अनिष्टं रूपम् अस्ति। तदेव लिख्यते कि नय समासे अपरस्य उत्तरपदार्थस्य प्राधान्यात् सर्वनामता सिद्ध्यति। अन्यथा संज्ञोपसर्जनीभूतास्तु सर्वादयः यदि उपसर्जनत्वं स्यात् तर्हि अभावस्य विशेषत्वं स्यात्, उत्तरपदार्थस्य विशेषणत्वं स्यात्। तदानीं सर्वशब्दस्य उपसर्जनीभूतत्वात् सर्वनाम संज्ञा न स्यात्। सर्वनाम संज्ञायाः अभावे असर्वस्मै इति इष्टं रूपं न स्यात्। अतः उच्यते कि नय समासे चापरस्य अपरस्य उत्तरपदार्थस्य प्राधान्यात् सर्वनामता सिद्धा इति भावः। आरोपितत्वं नय द्योत्यम्। असर्व इत्यत्र नयर्थः कः अस्ति? आरोपितत्वं। नय आरोपितत्वं नय द्योत्यम्। नयः द्वितीयार्थः अस्ति, अर्थात नय निपात अस्ति, निपातः अस्ति, अस्मात् कारणात् द्वितीयार्थः अस्ति आरोपितत्वम्। आरोपितत्वम् इत्यत्र आरोपितत्वम् आरोपविषयत्वम्। आरोपमात्रं नयर्थः, विषयत्वं संसर्गः इति भवद्भिः अवगन्तव्यम्। आरोपितत्वं नय द्योत्यं न ह्यसोप्यति अतिसर्ववत्, अर्थात सर्वान् अतिक्रांत इति अतिसर्वः तस्मै अतिसर्वाय। अतिसर्वस्मै इति रूपं न भवति, अतिसर्वाय इत्येव इष्टं रूपम् अस्ति। तत्र सर्वनाम संज्ञा न भवति, यतो हि अत्यर्थस्य प्राधान्यं तत्र जायते। अतः अत्यर्थस्य प्राधान्यं जायते, अस्मात् कारणात् अतिसर्व शब्दस्य सर्वनाम संज्ञा न भवति। यदि असर्व इत्यत्रापि उत्तरपदार्थस्य प्राधान्यं न स्यात् तर्हि येन प्रकारेण अतिसर्वशब्दस्य सर्वनाम संज्ञा न भवति तेनैव प्रकारेण अत्रापि उपसर्जनत्वात् सर्वनाम संज्ञा न स्यात्। अतः असर्व इत्यस्य आरोपितः सर्वः इत्यर्थो वर्तते। आरोपितः सर्वः इत्यर्थः स्वीक्रियते तर्हि असर्वस्मै इति इष्टं रूपं सिद्धं भवति। घटो नास्ति इत्यादौ किति सः बोधः भवति तर्हि घटो नास्ति इत्यादौ घटकर्तृक सत्ताभाव इत्येव अर्थः बोधो
इत्यर्थः एव बुध्यते, इत्यर्थस्यैव बोधो भवति। घटकर्तृक सत्ताभावः, अभावः एव तत्र विशेषतया प्रतीयते, अभावः तत्र विशेषतया प्रतीयते। घटकर्तृक सत्ताभावः घटो नास्ति इत्यादौ, तर्हि घटो नास्ति इत्यादौ तर्हि अत्र आरोपित घटः इति अर्थबोधो न जायते। आरोपितः घटः इत्यर्थः न बुध्यते। तर्हि तत्र आरोपितत्वं नैदोत्यम् इति ज अर्थः प्रतिपादितः कि आरोपितत्वम् आरोपविषयत्वं नयः द्वितीयार्थः अस्ति। तर्हि कथम् अत्र आरोपविषयत्वरूप अर्थः घटो नास्ति इत्यादौ तु नास्ति। तर्हि कथम् आरोपितत्वं नैदोत्यम्? तर्हि उच्यते कि अस्माकं मते स च घटकर्तृक सत्ताभावरूपः च अर्थः अभावस्य विशेषत्वेन प्रतीतिर्भवति। अयं जः पक्षः, अयं जः बोधः, स बोधः मानसः अर्थबोधः अस्ति। पश्चात् अयं बोधो जायते, शाब्दबोधस्तु एवं न जायते। अस्मात् कारणात् आरोप तत्वमेव तत्रापि नैदोत्यमस्ति इति एकः पक्षः। तर्हि कश्चन वदति अब्राह्मणः इति उच्यमाने, घटो नास्ति इति उच्यमाने आरोपितः घटः आरोपितः ब्राह्मणः इति अर्थः बुध्यते किम्? इति अर्थः न बुध्यते। तर्हि इति अर्थः न बुध्यते, तर्हि कथम् आरोपितत्वं नैदोत्यम् इति भवद्भिः उच्यते? तर्हि पक्षान्तरमपि प्रदीयते। यत् अन्योपि पक्षः अत्र वर्तते, स च पक्षः कः इति जिज्ञासायां लिखति कुण्डभट्टः। अभावो वा तदर्थोऽस्तु भाष्यस्य हि तदाशयात्, विशेषणं विशेष्यो वा न्यायतस्त्ववधार्यताम्। अभावो वा तदर्थोऽस्तु, अथवा पक्षः, अथवा माने अयम् अपि पक्षः स्वीकर्तुं शक्यते। अभावो वा तदर्थोऽस्तु, तदर्थोऽस्तु माने नयर्थोऽस्तु, नयः अर्थः अभावः वा अस्तु, अथवा वा माने अथवा नयर्थः अभावो अस्तु। भाष्यस्य हि तदाशयात्, भाष्यस्य आशयः तत्रैव अस्ति। भाष्यकारः अभावार्थकः एव नयशब्दः अस्ति इति प्रतिपादयति महाभाष्यकारः। इति भाष्यस्य हि तदाशयात् अविशेषणं विशेष्यो वा न्यायतस्तु अवधार्यताम्। तत्र विशेषणम् अभावः अभावरूपः जः नयर्थः अस्ति, नयर्थः अर्थात् नयः द्वितीयार्थः, अर्थ नयर्थ इत्यत्र अर्थपदेन द्वितीयार्थः एव अङ्गीकर्तव्यः इति भवद्भिः अवश्यमेव ज्ञातव्यं। यत् नयर्थः अर्थात् नयः द्वितीयार्थः, तन्नयः द्वितीयार्थः अभावरूपः अर्थः कथं बुध्यते? तदानीम् उच्यते कि महाभाष्यकारः वदति निमित्तपदार्थकः न इति, निमित्तपदार्थकः न इति नयसूत्रे महाभाष्यकारेण उक्तम्। नयसूत्रे महाभाष्यकारेण किमुक्तं? निमित्तपदार्थकः नय। निमित्तपदार्थकः नय, निवृत्तं पदार्थः यस्य, एवं विग्रह कर्तव्यः। निवृत्तः पदार्थः कथं न निवृत्तं पदार्थः? तदानीं नपुंसके भावे अक्त इत्यनेन अक्त प्रत्ययो भवति। सामान्य नपुंसकमिति नपुंसकलिङ्गे अयं शब्दः निष्पद्यते। अतएव निवृत्तं पदार्थो यस्य, यस्य नयः, निवृत्तं माने अभावः पदार्थः, निवृत्तम अभावः पदार्थः यस्य, यस्य अर्थात् जस्य नयः, स नयः अभावार्थकः। निवृत्तं पदार्थो यस्य इति विग्रहेण किमागच्छति कि अभावार्थकः नय शब्दः। निवृत्त शब्दस्य अभावरूपः अर्थः अत्र गृह्यते। अस्मात् कारणात् अभावार्थकः न इति, अभावार्थकः न।
अत्र कौण्डभट्ट प्राचीनयोर्मध्ये मतभेदः अस्ति। कैयटेन निवृत्तः पदार्थः यस्मिन् इत्यर्थः कृतः। निवृत्त पदार्थकः इत्यस्य विग्रह कैयटेन कृतः। निवृत्तः पदार्थः यस्मिन्, निवृत्तः अर्थात आरोपितः, आरोपितः पदार्थः यस्मिन्, निवृत्त पदार्थकः तत्र आरोपितार्थकः इति अर्थः कैयटेन प्रतिपादितः तन्न सम्यक् इति कौण्डभट्टः वदति। यतो हि अब्राह्मण इत्यस्य आरोपित ब्राह्मण्यस्य क्षत्रियादिर्प्रतीतिः न कदापि सम्भवति। अब्राह्मणः इत्यनेन आरोपित ब्राह्मण्यम् इत्यर्थः न कदापि प्रतीयते, अपितु ब्राह्मण भिन्न ब्राह्मण सदृशः इत्यर्थः एव बुध्यते। तर्हि क्षत्रिय आरोपित अब्राह्मण इत्यनेन आरोपित ब्राह्मण्यस्य क्षत्रियादिर्प्रतीतिः न जायते, न कस्यापि तथा बोधो भवति। अस्मात् कारणात् कैयटस्य आरोपितार्थकः निवृत्त पदार्थकः इत्यस्य आरोपितार्थकः न इति यः विग्रहः कृतः स न सम्यक्। अतः कौण्डभट्टेन कैयटस्य मतस्य प्रत्याख्यानं विहितम्। यत् आरोपित ब्राह्मणस्य प्रतीतिः अब्राह्मण इत्यनेन न कदापि जायते। अस्मात् कारणात् आरोपितार्थक रूपेण यः विग्रहः कृतः निवृत्त पदार्थक शब्दस्य कैयटेन तन्न सम्यक् अस्ति। तथा च आरोपित ब्राह्मण्य रूपः यः अर्थः यदि अर्थः बुध्यते तर्हि स अर्थः मानसः अस्ति, अर्थबोधः अस्ति, पश्चात् काले स बोधः जायते, वस्तुतः तथा बोधो न जायते। अतः आरोपितार्थकः इति यः विग्रहः कृतः कैयटेन तस्य खण्डनं विहितम् अत्र कौण्डभट्टेन। यदि एवं न स्यात् तर्हि नयर्था षड् भवन्ति। नयर्था के षड् सन्ति? तो जे नयर्था षड् भवन्ति तेषामपि वाच्यत्वं स्यात्, तेषामपि वाच्यतापत्तिः स्यात्। अस्मात् कारणात् बुध्यते, अस्मात् कारणात् उच्यते यत् तेषामपि तत्सादृश्यमभावादयः ये षड्नयर्थाः सन्ति तेषां वाच्यत्वापत्तिर्माभूत् इति एतदर्थं मानसरूपः च बोधः अस्ति सशाब्दबोधरूपेण नाङ्गीकर्तव्यः। षड्नयर्थाः ये प्रतीयन्ते ते पश्चात् तेषां बोधः मानसबोधः अस्ति, पश्चात्कालिकः बोधः भवति। अस्मात् कारणात् वाच्यार्थाः इति षड्नयर्थाः न सन्ति, अपितु मानसबोधाः वर्तन्ते। नया मानसबोधरूपेण एते अर्थाः बुध्यन्ते, एते षड् अर्थाः। के च ते षड् अर्थाः? तदानीम् उच्यते तत्सादृश्यमभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नयर्था षड् प्रकृतिता। तत्सादृश्यं तद्भिन्न तत्सदृश अभावः, तस्य अभावः प्रतियोगिनः अभावः, तदन्यत्वं प्रतियोगी भिन्नत्वम् अन्यपदेन भिन्न रूपार्थः गृह्यते। तदल्पता प्रतियोगी अल्पता, अप्राशस्त्यम अप्रसिद्धतया अप्रसिद्धि अप्रशस्तस्य भावः, अप्राशस्त्यम विरोधः इति षड्नयर्थाः सन्ति। तत्सादृश्यम् अभावः, तदन्यत्वं तदल्पता, अप्राशस्त्यम विरोधः इति षड्नयर्थाः सन्ति। इदानीम् उदाहरणद्वारा स्पष्टीक्रियते। तत्सादृश्यम् इत्यस्य
उदाहरणमस्ति परीक्षायाम् आगच्छति व्याख्यानार्थमपि अयं श्लोकः आगच्छति। अतः एतेषाम् उदाहरणानि नूनमेव ज्ञातव्यानि। तत्सादृश्यम् इत्यस्य उदाहरणमस्ति अब्राह्मणः। अत्र ब्राह्मण भिन्न ब्राह्मण सदृश रूपः अर्थः बुध्यते। ब्राह्मण भिन्नः ब्राह्मण सदृशः, ब्राह्मण भिन्न ब्राह्मण सदृशः क्षत्रियादयः, ब्राह्मण भिन्न ब्राह्मण सदृशः क्षत्रियादयः गृह्यन्ते। ब्राह्मण इत्यस्य तत्सादृश्य इत्यनेन यतोहि यत्र यत्र ब्राह्मणत्वं तत्र तत्र मनुष्यत्वम्, अत्र मनुष्यत्वेन सादृश्यं गृह्यते। प्रतियोगितावच्छेदकस्य व्यापकीभूतो धर्मः मनुष्यत्वम् अस्ति, मानवत्वम् अस्ति, अतः मानवत्वेन सादृश्यं गृह्यते। ब्राह्मण इत्यनेन पशूना नीयते, क्षत्रिय वैश्य शूद्र नीयते। अस्मात् कारणात् कथं, यतोहि सादृश्यं कथं गृह्यते, प्रतियोगितावच्छेदकस्य व्यापकीभूतो जो धर्मः स धर्मः सादृश्यत्वेन गृह्यते। प्रतियोगी अस्ति ब्राह्मणः, प्रतियोगितावच्छेदकं ब्राह्मणत्वं, यत्र यत्र ब्राह्मणत्वं तत्र तत्र मानवत्वं मनुष्यत्वं, प्रतियोगितावच्छेदकस्य व्यापकीभूतो धर्मः मनुष्यत्वेन सादृश्यं गृह्यते। अतः मानवः एव अब्राह्मणमान इति उच्चारिते सति कश्चन मानवः आनीयते। अब्राह्मण इत्यस्य उदाहरणम्, अब्राह्मण इति तत्सादृश्यम् इत्यस्य उदाहरणं। तत्सादृश्यम् अभावश्च, अभाव इत्यस्य उदाहरणमस्ति अपापं, पापस्य अभावः। अत्र नयः अर्थः अभावः अस्ति, पापस्य अभावः। तत्सादृश्यतम् अभावश्च तदन्यत्वम् अनस्व इति उच्चारिते सति अनस्वपदेन किं बुध्यते, तदन्यत्वम् अश्वभिन्नत्वम्। अनस्व मने अश्वभिन्नः कश्चन आनीयते, तद् अनस्वः। तदल्पता अनुदरा कन्या, न उदरा अनुदरा। अत्र कस्याश्चित् कन्यायाः उदरं न भवति इति वक्तुं न शक्यते। कन्यायाः उदरं तु भवति किन्तु अल्पम् उदरमस्ति। अल्पम् उदरम्, अल्प उदर विशिष्टा कन्या इति अनुदरा कन्या इत्यस्य अर्थः। अत्र अल्परूपः अर्थः नयर्थः अस्ति। नयः अर्थः अल्परूपः अर्थः। अनुदरा कन्या। अप्राशस्त्यम् अपसौ वा अन्य गो अश्वेभ्यः। अपशु शब्दः कस्मिंश्चित् विशेषे अर्थे प्रसिद्धः नास्ति, अप्रसिद्धः अस्ति। अतएव उच्यते अपशवः गो अश्वेभ्यः। गो अश्वेभ्यः अन्य अपशवः, माने गां परित्यज्य अश्वं परित्यज्य पशवः इत्येव अपशवः इत्यस्य अर्थः। तर्हि अप्रसिद्धिः अस्ति, अस्मात् कारणात् उच्यते यत् गो अश्वेभ्यः अन्ये पशवः। अप्राशस्त्यं विरोधश्च, विरोध इत्यस्य उदाहरणमस्ति अधर्मः, धर्मविरोधी, धर्मविरोधी इत्यर्थः अस्ति। अतः तत्सादृश्यादयः ये अर्थाः सन्ति तेषाम् उदाहरणानि भवद्भिः ज्ञातानि पठितानि। एते जे षड् अर्थाः सन्ति ते षड् अर्थाः कीदृशाः सन्ति, एतेषाम् अर्थानां मानसः बोधो जायते। नयः वाच्यार्थः नास्ति, पश्चात्कालिकः बोधः भवति। विशेषणं विशेष्यो वा न्यायतस्तु अवधार्यताम्। अत्र अभावरूपः यः अर्थः नयर्थः अस्ति, स अभावरूपः अर्थः, स अभावरूपः अर्थः विशेषणमपि भवितुमर्हति। विशेषणपक्षे दीयते यत् प्रतियोगिन इति शेषः। प्रतियोगिन विशेषणं, प्रतियोगिन किं भवति, विशेषणं भवति। यथा असर्वशब्द
असर्वसपदे सर्वनाम संज्ञा। असर्वशब्दः न सर्व असर्वः सर्व अभावः सर्वाभावः सर्वाभावः इति अयम् अर्थः न बुध्यते। अभावः विशेषणं भवति, अर्थात अभाव विशिष्ट सर्वः। अभाव विशिष्ट सर्वः तत्सर्व शब्दस्य उत्तर पदार्थस्य प्राधान्यं भवति। यदि अभाव रूपः अर्थः विशेषणं भवति तर्हि सर्व शब्दस्य प्राधान्यं भवति। सर्व शब्दस्य प्राधान्यं भवति तर्हि सर्वनाम संज्ञा सिद्धा भवति। असर्वस्म इति रूपं सिद्धं भवति। अनेक मन्य पदार्थे अनेकया अनेकं मन्य पदार्थे इत्यत्र अनेकम् इत्यत्र एकवचनम्। एक शब्दस्य प्राधान्यमस्ति, अभावस्य विशेषणत्वमस्ति, अस्मात् कारणात् एक शब्दस्य प्राधान्यमस्ति, तर्हि एकवचनं जायते। अनेकया इत्यत्रापि सिद्ध्यते, अनेकया इत्यत्रापि एकवचनं जायते। यतो हि एकवचनस्य प्राधान्यमस्ति। एकवचनस्य अनेकम् इत्यत्र एकस्य प्राधान्यमस्ति, अस्मात् कारणात् एकवचनम्। एकरूपः अर्थः प्राधान्येन बुध्यते अनेकम् इत्यत्र। अभावरूपः अर्थः विशेषणमस्ति। यदि अभावरूपः अर्थः विशेष्यं स्यात् तर्हि एक पदं विशेषणं स्यात्। तर्हि एक शब्दस्य च अर्थः तस्य उपसर्जनीभूतत्वं स्यात्, विशेषणत्वं स्यात्। तदानीम् एकवचनं भवितुं न शक्यते। एवमेव अनेकया इत्यत्रापि एकवचनं भवितुं न शक्यते। अब्राह्मण इत्यत्र उत्तरपदार्थस्य प्राधान्यात् तत्पुरुष अब्राह्मण इत्यत्र तत्पुरुष समासः अस्ति। तत्पुरुष समासः कथम् उत्तरपदार्थस्य प्राधान्यम्? अभाव अब्राह्मण इत्यत्र नयः च अर्थः भावः स अर्थः विशेषणं भवति। अस्मात् कारणात् ब्राह्मणस्य प्राधान्यं भवति। उत्तरपदार्थस्य प्राधान्यात् सर्वनाम तत्पुरुष समासत्वं भवति। ब्राह्मण इत्यत्र अत्वं भवसि अभावस्य विशेषणत्वं, नयर्थस्य विशेषणत्वं, अत्वम् इत्यस्य विशेष्यत्वम्। अतः अत्वम् इत्यत्र मध्यम पुरुष व्यवस्था सिद्ध्यति। तिङ् सामानाधिकरणं जायते। जुष्मदर्थेन सह तिङ् सामानाधिकरणं भवति। अनहं भवामि इत्यत्र उत्तम पुरुषम् उत्तम असमदर्थेन सह तिङ् सामानाधिकरणं जायते। यदि मद्भिन्नः त्वद्भिन्नः मद्भिन्नः त्वद्भिन्नः इत्यर्थः स्यात्, भिन्न अर्थस्य प्राधान्यं स्यात्, तर्हि जुष्मदर्थस्य विशेषणत्वं स्यात्, तर्हि पुरुष व्यवस्था न सिद्धा, पुरुष व्यवस्था सिद्धा न स्यात्। अतएव पुरुष व्यवस्था सिद्धा भवति। यतो हि अभावरूप अर्थः विशेषणं भवति। अतएव पुरुष व्यवस्था सिद्धा भवति। सामानाधिकरणम् उपपद्यते। तिङ्वाच्यकारकवाची जुष्मत्समानाधिकरण जुष्मदर्थेन सह सामानाधिकरणं जायते तर्हि मध्यम पुरुष भवति। अस्मदर्थेन सह तिङ् सामानाधिकरणं भवति तर्हि उत्तम पुरुषः भवति। यदि तत्पदार्थस्य प्राधान्यं भविष्यति, अभाव अत्वम् इत्यत्र तत्पदार्थस्य जुष्मदर्थस्य प्राधान्यं भविष्यति, तदानीमेव तिङ् सह सामानाधिकरणं भविष्यति। जुष्मदर्थेन सह जुष्मदर्थस्य तिङ् सह सामानाधिकरणं भविष्यति। अनहं भवामि इत्यत्र अस्मदर्थेन सह तिङ् सामानाधिकरणं भविष्यति। तिङ् सह अस्मदर्थस्य सामानाधिकरणं तदानीं भविष्यति। तदानीम् उत्तम पुरुषः भवितुम् अर्हति। अस्मात् कारणात् विशेषण अभाव रूपः अर्थः तस्य विशेषणत्व स्वीकारेपि न काचित् हानिः। अतः विशेषण पक्षोपि स च अभाव रूपः अर्थः विशेषणं भवति इति एकः पक्षः। विशेषो वा विशेषपक्षेपि समाधानं दत्तमस्ति। इदानीं विशेषपक्षे समाधानं दीयते। विशेषो वा प्रतियोगिनी विशेष्यमिति। प्रतियोगिनी विशेषो भवति। नयर्थः भावः विशेषो भवति। अयं भावः तत्र एकं सूत्रमस्ति। एतत् तदोः सुलोपोको अनय समासे हलि।
अत्र अनय समासे किम् एतत् तत्सम्बन्धी जसु भवति तस्य लोपः भवति। एष विष्णुः एतत् सम्बन्धी सु अस्ति तस्सु इत्यस्य लोपः भवति। एष विष्णुः स शम्भुः तत्शब्दस्य सु अस्ति लोपः भवति। अनय समासे किम् असः शिवः असः शिवः अत्र नय समासः अस्ति। नय समासः अस्ति तर्हि तत्सम्बन्धी सु इत्यस्य यदि अनय समासे इति पदं न स्यात् तर्हि असः शिव इत्यत्रापि सुलोपः स्यात्। असः शिव इत्यत्र सुलोपो मा भूत् इत्यत्र अनय समासे यतो हि असः इत्यत्र नय समासः अस्ति अस्मात् कारणात् सुलोपो न जायते। अत्र जिज्ञास्यते अत्र जिज्ञासा उदेति यत् यदि अभावरूपः अर्थः नयः च अभावरूपः अर्थः अस्ति स च अभावरूपः अर्थः यदि विशेषणं भवति विशेषणं स्यात् तर्हि अनय पदस्य आवश्यकता न स्यात्। यतो हि असः इत्यत्र यदि असः इत्यत्र विशेष प्रतियोगिन विशेषत्वम् अनय इति पदम् इदम् अस्ति इदम् अवगन्तव्यम् क्षम्यताम् इदम् अवगन्तव्यम् अनयपदस्य अनयपद ज्ञापकात् अत्र विशेषत्वम् अंगीकार्यम्। अत्र अनय समासे इति पदं ज्ञापकम् अस्ति। कथं ज्ञापकम् अस्ति यदि तर्हि भवन्तः एकवारं भवद्भिः ध्यानं दातव्यम्। अयं भावः गौणत्वेपि नय समासे एतत् तदोः सुलोपोको अनय समासे हलि इति ज्ञापकात् सर्वनाम संज्ञा नानुपन्ना। उच्यते कि असर्व इत्यत्र असर्वस्म इति पदं न स्यात् तदानीम् असर्वस्म इति रूपं न स्यात्। इदमस्ति कि असर्वस्मै इति पदं तदानीं न स्यात्। यदि विशेष्यः स्यात् अभावरूपः अर्थः विशेष्यः स्यात् तर्हि असर्व इत्यत्र अभावरूपः अर्थः विशेष्यः अस्ति। सर्वशब्दः यः अस्ति स सर्वशब्दः विशेषणमस्ति तो उपसर्जनीभूतो जातः। विशेषणम् अर्थात् उपसर्जनं तो उपसर्जनीभूतो जातः। तत्सर्वशब्दः उपसर्जनीभूतः तत्संज्ञोपसर्जनीभूतास्तु न सर्वादयः। तो असर्वस्मै इति रूपं कथं भविष्यति इति प्रश्नः अस्ति। एतत् प्रश्नस्य निराकरणाय एव एतत् तदोः सुलोपोको अनय समासे हलि इति अनय समासे इति ज्ञापकात् अत्र सर्वनाम संज्ञा भविष्यति इति उच्यते। यत् अनय समासे यदि विशेष्यत्वं स्यात् तर्हि उत्तरपदार्थ तर्हि सर्वशब्दस्य प्राधान्याभावात् सर्वशब्दस्य उपसर्जनीभूतत्वात् असर्वस्मै इति रूपं न स्यात्। तदानीम् उच्यते कि तदानीम् अनय इति पदं किमर्थम् अनय इति पदं व्यर्थं स्यात्। कथम् अनय इति पदं किमर्थं दीयते असः शिवः इत्यत्र सुलोपो मा भूत्। तदानीम् उच्यते असः शिव इत्यत्र सुलोपस्य प्राप्तिरेव नास्ति। कथम असः शिव इत्यत्र सुलोपस्य प्राप्तिर्नास्ति। तदानीम् उच्यते असः इत्यत्र सुलोपो मा भूत् इत्येतदर्थमेव अनय समासे इति पदं दीयते सूत्रे। तो असः इत्यत्र सुलोपस्य प्राप्तिर्नास्ति। कथं प्राप्तिर्नास्ति असः शिव इत्यत्र असः इत्यत्र तत्शब्दः सर्वनामवाचकः अस्ति। एतत् तदोः सुलोपो अको पद सामर्थ्य अकस् शब्द साचर्यात् अत्र तत्शब्दः सर्वनामवाचकः गृह्यते। तर्हि असः इत्यत्र तत्शब्दः सर्वनामवाचको न भविष्यति। कथं सर्वनामवाचको न भविष्यति यतो हि नयर्थः अभावः विशेष्यः अस्ति। तत्शब्दः विशेषणीभूतश्चेत् तर्हि संज्ञोपसर्जनीभूतास्तु न सर्वादयः। तर्हि सर्वनाम संज्ञा न स्यात्। यदि सर्वनाम संज्ञा न स्यात् तर्हि अनयपदं व्यर्थं स्यात्। अनयपदं व्यर्थं सत् ज्ञापयति यत् अत्र समासः भवति। सर्वनाम्नः विशेषणत्वे सत्यपि सर्वनाम संज्ञा सिद्धा भवति। तर्हि असर्वस्मै इति रूपम् अभावस्य विशेषत्वे सत्यपि असर्वस्मै इति इष्टं रूपं भवितुमर्हति अनय समासे इति परिज्ञापकात्। तर्हि उच्यते अनेकम् इत्यत्र एकवचनं कथं संगच्छते। यदा विशेषणमासीत् तदानीं
नयर्थभाव विशेषणम् आसीत् तदानीम् एकशब्दस्य प्राधान्यम् आसीत् अस्मात् कारणात् एकवचनम् आसीत् अनेकम् इत्यत्र तदानीम् उच्यते कि अनेकम् अनेकया इत्यादौ विशेष्यपदम् अध्यार्यम् सुप्सुपा इति सुपामन्त्रिते पराङ्गवत्स्वरे इति एकं सूत्रमस्ति ततः सुप इति अनुवर्तते सुप इति अनुवर्तते तर्हि अनेकं सुबन्तं तत्सुप इति विशेष्यानुरोधात् अनेकम् इत्यत्र एकवचनमस्ति जोषया इति विशेष्यानुरोधात् अनेकया इत्यत्र एकवचनमस्ति अतएव अनेके पतत्यनेके जलधोर्योर्मयः इत्यादिकं संगच्छते अतएव अनेके माने विशेष्य अभाव रूपस्य अर्थस्य विशेषत्वं भवति अस्मात् कारणात् अनेके इत्यपि प्रयोगो भवति अनेके इति प्रयोगं अनेके उदाहरणमस्ति पतत्यनेके जलधेर्योर्मयः तत् अनेके इति रूपं भवति अनेके इति रूपं कदा भविष्यति यदा अभावनयः अभावरूपः ज अर्थः अस्ति स अभावरूपः अर्थः विशेष्यः स्यात् तदानीम् अतएव तदानीम् उच्यते अत्वं भवसि इत्यत्र पुरुष व्यवस्था अत्वं भवसि मध्यम पुरुष व्यवस्था कथं भविष्यति अनहं भवामि इत्यत्र पुरुष व्यवस्था कथं भविष्यति यतोहि अत्वं भवसि अत्र यदा विशेषणम् आसीत् अभावः नयः अभावरूपः ज अर्थः अस्ति स यदा विशेषणं भवति तदानीं तत्शब्दस्य प्राधान्यम् आसीत् अनहम् इत्यत्र अस्मत् शब्दस्य प्राधान्यम् आसीत् अस्मात् कारणात् तिङासः सामानाधिकरणम् आसीत् जुष्मदर्थस्य अस्मदर्थस्य सामानाधिकरण्यात् तिङासः सामानाधिकरणम् आसीत् अस्मात् कारणात् पुरुष व्यवस्था आसीत् जुष्मद्युत्पत्ते समानाधिकरणे स्थानिन्यपि मध्यम अस्मदुत्तम इत्यनेन इदानीं कथं स्यात् यदि विशेषणं स्यात् तर्हि उच्यते अत्वम् इत्यत्र जुष्मद् अस्मत् शब्दोः अत्वं भवसि अनहं भवामि इत्यादौ जुष्मद् अस्मदोः शब्दस्य तद्भिन्ने लक्षणा जुष्मद् भिन्ने तत्र त्वत्शब्द जुष्मदर्थस्य प्राधान्यं त्वत्शब्दस्य अर्थः एव भवति तद्भिन्नः अनहम् इत्यत्र अहं शब्दः ज अस्ति अस्मत् शब्दः अस्ति तस्यैव अर्थः अस्ति मद्भिन्नः तत्र नय पदं तात्पर्यग्राहकं भवति अतः तत्पदस्यैव अर्थः अस्ति तत्पदस्यैव अर्थः मत्पदस्यैव अर्थः अस्ति तेनैव सह सामानाधिकरणम् अस्ति जुष्मदर्थः एव त्वद्भिन्नः अस्मदर्थः एव मद्भिन्नः तेन सह तिङ सामानाधिकरणं भवति अस्मात् कारणात् पुरुष व्यवस्था भी सुपपादा भवति न काचिद् हानिः इत्यनेन प्रकारेण अभावरूपः अर्थः नयर्थः अस्ति इत्यपि पक्षान्तरः अस्ति द्वितीय पक्षः अस्ति अयम् अभावरूपः अर्थः विशेष्य रूपेणापि स्वीकर्तुं शक्यते विशेषण रूपेणापि स्वीकर्तुं शक्यते विशेष्यं विशेषणो वा न्यायतस्त्ववधार्यताम् इत्यस्यं भावः इत्येव नयर्थः अस्तु नमो नमः।